कल्यता मम कुरुष्व तावतीं कल्यते भवदुपासनं यया स्पष्टमष्टविधयोगचर्यया पुष्टया श्रुतव तुष्टिमाप्नुयाम्। ब्रह्मचर्यदृढतादिभिर्यमैः आप्लवादिनियमैश्च पाविता कुर्महे दृढममी सुखासनं पङ्कजाद्यमपि वा भवत्पराः। तारमन्तरनुचिन्त्य सन्ततं प्राणवायुमभियम्य निर्मलाः इन्द्रियाणि विषयादतापहृत्या स्महे भवदुपासनोन्मुखाः। अस्फुटेव पुषिते प्रयत्नतो धारयेम दिशनां मुहुर्मुहुः तेन भक्तिरसमन्तरार्द्रताम् उद्वहेम भवदङ्घ्रिचिन्तकाः। विस्फुटावयवभेदसुन्दरं त्वद्वपुः सुचिरशीलनावशात् आश्रमं मनसि चिन्तयामहे ध्यानयोगनिरताः त्वदाश्रयाः। ध्यायतां सकलमूर्तिमीदृशीम् उन्मिषन्मधुरताहृतात्मनां सान्द्रमोदरसरूपमान्तरं ब्रह्मरूपमयि तेव भासते। तत्समास्वदनरूपिणीं स्थितिं त्वत्समाधिमयि विश्वनायक आश्रिताः पुनरतः परिच्युतौ आरभेमहि च धारणादिकम्। इत्थमभ्यसननिर्भरोल्लसत्वत्परात्स्मत्सुखकल्पितोत्सवाः मुक्तभक्तकुलमौलितां गताः सञ्चरेम शुकनारदादिवत्। त्वत्समाधिविजये तु यः पुनर्मङ्क्षुमोक्षरसिकः क्रमेण वा योगवश्यमनिलं षडाश्रयैः उन्नयत्यजः सुषुम्नया शनैः। लिङ्गदेहमपि सन्त्यजन्नथो लीयते त्वयि परे निराग्रहः ऊर्ध्वलोककुतुकी तु मूर्धतः सार्धमेव करणैर्निरीयते। अग्निवासरवलर्क्षपक्षगैः उत्तरायणजुषा च दैवतैः प्रापितो रविपदं भवत्परो मोदवान् ध्रुवपदान्तमीयते। आस्थितोऽथमहरालये यदा शेषवक्त्रदहनोष्मनार्ध्यते ईयते भवदुपाश्रयस्तदा वेधसः पदमतः पुरैव वा। तत्र वा तव पदेऽथवा वसन् प्राकृतप्रलययेति मुक्ततां स्वेच्छया खलु पुरापि मुच्यते संविभिद्य जगदण्डमोजसा। तस्य तक्षितिपयो महो निलद्यो महत्प्रकृति सप्तकावृतिः तत्तदात्मकतया विशन् सुखी याति ते पदमनावृतं विभो। अर्चिरादिगतिं ईदृशीं व्रजन् विच्युतिं न भजते जगत्पते सच्चिदात्मक भवद्गुणोदयान् उच्चरन्तमनिलेश पाहि माम्।